श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 62तमः सर्गः। सीतामपश्यन् धर्मात्मा शोकोपहतचेतनः विललापमहाबाहु रामः कमललोचनः। पश्यन्निव च तां सीताम् अपश्यन् मदनार्दितः उवाच राघवो वाक्यं विलापाश्रयदुर्वचम्। त्वमशोकस्य शाखाभिः पुष्पप्रियतया प्रिये आवृणोषि शरीरं ते मम शोकविवर्धिनी। कदलीस्कन्धसदृशौ कदल्या संवृतावुभौ ऊरू पश्यामि तौ देवी नासि शक्ता विगूहितुम्। कर्णिकारवनं भद्रे हसन्ती देवि सेवसे अलं ते परिहासेन मम बाधावहेन वै। परिहासेन किं सीते परिश्रान्तस्य मे प्रिये अयं स परिहासोऽपि साधु देवि न रोचते। विशेषेणाश्रमस्थाने हासोऽयं न प्रशस्यते अवगच्छामि ते शीलं परिहासप्रियं प्रिये। आगच्छ त्वं विशालाक्षी शून्योऽयमुटजस्तव। सुव्यक्तं राक्षसैः सीता भक्षिता वा हृतापि वा न हि सा विलपन्तं माम् उपसम्प्रैति लक्ष्मण। एतानि मृगयूथानि साश्रुनेत्राणि लक्ष्मण शंसन्तीव हि वैदेहीं भक्षितां रजनीचरैः। हा ममार्ये क्व यातासि हा साध्वि वरवर्णिनि हा सकामा त्वया देवी कैकेयी सा भविष्यति। सीतया सह निर्यातः विना सीतामुपागतः कथं नाम प्रवेक्ष्यामि शून्यमन्तःपुरं पुनः। निर्वीर्य इति लोको मां निर्दयश्चेति वक्ष्यति कातरत्वं प्रकाशं हि सीतापनयनेन मे। निवृत्तवनवासश्च जनकं मिथिलाधिपं कुशलं परिपृच्छन्तं कथं शक्ष्ये निरीक्षितुम्। विदेहराजो नूनं मां दृष्ट्वा विरहितं तया सुतास्नेहेन सन्तप्तः मोहस्य वशमेष्यति। अथवा न गमिष्यामि पुरीं भरतपालितां स्वर्गोऽपि सीतया हीनः शून्य एव मतो मम। मामिहोत्सृज्य हि वने गच्छायोध्यां पुरीं शुभां न त्वहं तां विना सीतां जीवेयं हि कथञ्चन। गाढमाश्लिष्य भरतः वाच्यो मद्वचनात् त्वया अनुज्ञातोऽसि रामेण
पालयेति वसुन्धराम्। अम्बा च मम कैकेयी सुमित्रा च त्वया विभो कौसल्या च यथा न्यायम् अभिवाद्या ममाज्ञया रक्षणीया प्रयत्नेन भवता सोक्तकारिणा सीतायाश्च विनाशोऽयम् मम चामित्रकर्षण विस्तरेण जनन्या मे विनिवेद्यस्त्वया भवेत् इति विलपति राघवे सुदीने वनमुपगम्य तया विना शुकेस्या भयविकलमुखस्तु लक्ष्मणोऽपि व्यथितमना भृशमातुरो बभूव। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 62तमः सर्गः।